ओम श्री परमात्मने नमः। लक्ष्मीनाथसमारम्भां नादयाम्नमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। यतिपतिपदभृङ्गं कौशिकाब्धि सचन्द्रं षडरिपुमतसक्तं वादिसिंहार्यभक्तं कमलनयनमार्यानन्तवर्यैकशिष्यं सकलबुधवरिष्ठं योगिराजं भजामि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। भक्तवत्सल भगवान को। अखिल कोटि ब्रह्मांड नायक पर ब्रह्म परमात्मा भगवान सर्वेश्वर को वाङ्मयी मूर्ति श्रीमद् भागवत महापुराण सदा जय। आज पनि नित्य पाठ अंतर्गत नवम स्कंद को 9 अध्याय को पाठ आरंभ हुन गइरहेको छ। ओम नमो भगवते वासुदेवाय। अथ नवमोऽध्याय। श्री शुक उवाच अंशु मां सतपस्तेभ्ये गङ्गानयनकाम्यया कालं मान्तं न शक्नोत् तत्कालेन संस्थितः दिलीपस्तत्सुतः तद्वदसक्तः कालमेवान् भगीरथस्तस्य पुत्रः तेभ्यः स सुमहात्तपः दर्शयामास तं देवी प्रसन्ना वरदास्मिते इत्युक्तः स्वमभिप्रायं ससंजा वनतो निपः कोऽपिधारयिता वेगं पतन्त्या मे मयि तले अन्यथा भूतलं भित्त्वा नृपयाचैर्जातलं किं चाहं न भुवं यस्य नरमय्या मृजन्त्यगं मृजामि तदगं कुत्र राजन्स्तत्र विचिन्त्यताम्। भगीरथ उवाच साधवो न्यासिना शान्ता प्रमिता लोकभावना हरन्त्यगं तेङ्गसङ्गते स्वतेऽगभिद्धरि धारयिष्यति ते वेगं रुद्रत्वात्मा शरीरिणं यस्मिन्नोतमिदं प्रोतं विषं साठी वदन्तुषु इत्युक्तः स निपो देवं तपसा तोषयच्छिवं कालेनाल्पि यजा राजन् तस्य स समतुष्यत तथेति राज्ञा भीतं सर्वलोकहितः शिवः ददारावहितो गङ्गां पादपूतः जलामरे भगीरथः स राजर्षिर्निन्यभुवनभावनिं यत्र स्वपितॄणां देहा भस्मीभूताः स्मशेरते रथेन वायुवेगेन प्रयान्ता मनुधावति तेषान् पुनन्ति निर्दग्धान् आसिञ्चत् सगरात्मजान् यजलस्पर्शमात्रेण ब्रह्मदण्डाताभिः सगरात्मजा दिवं जग्मु केवलं देहभस्मभिः भस्मीभूताङ्गसङ्गेन स्वर्यातः सगरात्मजा किं पुनः श्रद्धया देवीं ये सेवन्ते धृतव्रता न ये तत्परमाश्चर्यं सोऽर्जुन्या यदि योदितम् अनन्तचरणं भोज प्रसूताया भवच्छितः सन्निवेश मनो यस्मिन् श्रद्धया मुनयो मलः त्रैगुण्यं तुष्टेजं हित्वा सद्यो याता तदात्मतां श्रुतो भगीरथा जगे तस्य नाभो परो भवत् सिन्धुद्वीपस्ततः तस्मादयुतायु ततो भवत् ऋतुपर्णो नलसको योष विद्या मया नलत् तत्त्वहृदयं चास्मै सरकामस्तुतः ततः सुधा तत्पुत्रो मदयन्ति पतिर्निप आयुर्मित्र संयम्बे कल्मासाङ्ग्रीमुत क्वचित् वशिरशापद्रक्षोभो धनपत्या सुकर्मणः राजो भज किं निमित्तो गुरोः शाप सौदास च महात्मनः एतद्वेदितुमिच्छामः कथ्यतां न रहो यदि। श्रीशुक उवाच सौदासो मृगयां किञ्चित् चरणरक्षो जगानः मुमुच भ्रातरं सोत गतः प्रति चिकीर्षया सचिन्तयन्नगं राज्ञा सुधरूपधरो गृहे गुरवे भोक्तुकामाय भक्त्वनिन्येन रामिषं परिवेक्षमाणं भगवान् विलोक्य वक्षमञ्जसा राजानमसपत्कृतो रक्ष एवं भविष्यति रक्षाकृतं तद्विद्युता चक्रे द्वादशवार्षिकं सोप्य पुञ्जलिनादाय गुरुं सप्तं समुद्यत वारितो मदयन्त्याभो मृषति पादयोर्जाहो दिशाकं भवनिं सर्वं पश्यन् जीवमयं नृपा राक्षसम्भावमापन्नः पादे कल्मषतां गतः व्यवाय काले तदृशे वनौ गौतं पति द्विजौ क्षुधार्थो जगृहे विप्रं तत्पत्न्याः कृतार्थवद न भवान् राक्षसः साक्षात् दीक्षकूणां महारथ मदयन्त्यः पतिर्वीरनाधर्मं कर्तुमर्हसि देहि मे पत्यकामाय अग्रतार्थं पतिं द्विजं देहोऽयं मानसो राजन् पुरुषस्य अखिलार्थतः तस्मादस्य पदो वीर सर्वार्थपद उच्यते एष हि ब्राह्मणो वेदवान् तपशीलगुणान्वितः हरिराधैश्वर ब्रह्म महापुरुष संहितं सर्वभूतात्मभावेन भूतेषन्तरितं गुणैः स्वयं ब्रह्मर्षि पर्यते राजसि प्रवरात् विभो कथमर्हति धर्मज्ञ पदं पितुरिवात्मजा तस्य साधुरपापस्य भ्रूणस्य ब्रह्मवादिनः कथं पदं यथा बभ्रुर्मन्यते सन्मतो भवान् यद्ययं क्रियते भक्षतरिमं खाद पूर्वतः न जीविष्य विना येन क्षणं च मृतकं यदा एवं करुणभाषेण्या विलपन्त्या अनाथवद व्याघ्रपशुमिव खादत् सौदासः शापमोहितः ब्राह्मणी भिक्षति दिशुं पुरुषादेन भक्षितं शोचन्त्यात्मानमुर्भिषमसपत्कुपिता सती यस्मान् मे भक्षितः पापकामर्तायाः पतिस्त्वया तवापि मृत्युराधानात् कृतः प्रज्ञदर्शितः एवं मित्रसं सप्तापतिलोकपरायणः तदस्ति निशमिधेग्नौ प्राच्यवर्तुर्गतिं गता विशापो द्वादशाब्दान्ते मैथुनाय समुद्यत विज्ञाय ब्राह्मणी शापं महिष्या च निवारित ततः ऊर्ध्वं स तत्याज त्रिशुकं कर्मणा प्रजा
वशिष्ठ तदनु ज्ञातो मदयन्त्यां प्रजा मदाद सा वै सप्तसमा गर्भमभिभ्रन्न विजायत जग्नेस्मानोदरं तस्या सोऽस्मगतेन गत्यते अस्मकन्मूलको यज्ञैः स्त्रीभिः परिरक्षिता नारी कवचयित्युतो निक्षत्रे मूलको भवत् ततो दशरथ तस्मात् पुत्रायण बिडस्ततः राजा विशसौ यश खट्वाङ्गश्चक्रवर्त्यभूत् यो देवैरर्थितो दैत्या नवधीति दुर्जय मुहूर्तमायुर्ज्ञात्वैत्य स्वपुरं सन्दधे मनः न मे ब्रह्मकुलात् प्राणः कुलदैव न चात्मजा न स्त्रियो न मही राज्यं न दारा चाधिपल्लवा न बाल्येऽपि मतिर्मह्यम् अधर्मे रमते क्वचित् न पश्यम् उत्तमश्लोकात् अन्यत् किञ्चन वस्त्वम् देवै कामवरो दत्तो मह्यं त्रिभुवनेश्वरै न वृणेतमां कामं भूतभावन भावन ये विक्षिप्तेन्द्रियधियो देवा ते स्वरिदित्यतं न विन्दन्ति प्रियं शश्वतात्मानं किमुता परे अथे समाया रचितेषु सङ्गं गुणेषु गन्धर्वपुरोपमेषु रूढं प्रकृतात्मनिभिः स्वकर्तुर्भावेन हित्वा तमहं प्रपद्ये इति व्यवसितो बुद्ध्या नारायण गृहीतया हित्वान्यभावमज्ञानं ततः स्वं भावमाश्रिता यत्तद् ब्रह्म परं सूक्ष्ममशून्यं शून्यकल्पितं भगवान् वासुदेवेति यं गृह्णन्ति स त्वदा यत्तद् ब्रह्म परं सूक्ष्ममशून्यं शून्यकल्पितं भगवान् वासुदेवेति यं गृह्णन्ति स त्वदा हरि ओं तत्सदिति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सूर्यवंशानुवर्णने नवमोऽध्याय हरये नमः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः श्रीकृष्णचन्द्र भगवान् को लक्ष्मी नारायण भगवान् को जय जय श्री राधे श्याम।